रसमा मुहुरहो रसिकाः भुवि भावुकाः सम्यक् श्लोकैकश्रवणपठनमात्रेण कलिकृताखिलमलापनोदनपटुतरे श्रीमद्भागवते महापुराणे द्वितीयस्कन्धे प्रथमाध्याये द्वाविंशति श्लोकः एकविंशतिश्लोकः। हरैर्मः रजस्तमोभ्याम् आक्षिप्तं विमूढं मन आत्मनः यच्छेत् वारणया धीरो हन्तिया तत्कृतं मलम् इति वर्तते। अखण्डध्यानं प्रति किं करणीयम्? खण्डध्यानं किम् इति एतावत्पर्यन्तम् उक्तम्। अखण्डध्यानम् अनुसरणीयम् इति यदि इच्छा वर्तते तर्हि किं करणीयम् इति इदानीम् अखण्डध्यानस्य उपायः इदानीम् अत्र उच्यते। न गच्छति। हरि ओम्। अखण्डध्यानस्य उपायः कः इति इदानीम् उच्यते। रजस्तमोभ्याम् आक्षिप्तं विमूढं मन आत्मनः इति। रजसा आक्षिप्तम् अतः अर्थात् इतस्ततो विषयैः आकृष्टम्। तमसा विमूढं कृत्याकृत्यज्ञानशून्यम् आत्मनः स्वस्य मनः धारणया तैलधारावत् अव्युच्छन्नया स्मृत्या यच्छेत् विषयेभ्यः आहृत्य ध्येयमग्नं कुर्यात्। या धारणा तत्कृतं रजस्तमोभ्याम् आप्तं रागाविद्यादिमलं हन्ति तया इत्यन्वयः इति अत्र लिखितम्। अत्र किमुच्यते इदानीं? रजस्तमोभ्याम् आक्षिप्तम् अस्माकं मनः वर्तते इति उक्तं। मनः आक्षिप्तं विमूढं वर्तते अस्माकं मनः। मनसः किं भवति? मनसः इतस्ततः चलनं भवति। विषयपदार्थान् प्रति इदं मनः गच्छति। कुतः गच्छति इति चेत् यदा अस्माकं मनसि रजोगुणस्य आविर्भावः भवति, यदा रजोगुणः उत्कटो भवति तदानीम् अस्माकं मनः विषयपदार्थान् उद्दिश्य तत्र धावति। तदेव उक्तं रजस्तमोभ्याम् आक्षिप्तं विमूढं मनः इति उक्तम्। अर्थात् रजोगुणेन आक्षिप्तं सत् अस्माकं मनः इतस्ततः विषयैः आकृष्टं प्रति तत्र मनः गच्छति इति एकः विचारः। अपरः तमसा आक्षिप्तम् इति वर्तते। तमसा विमूढं भवति। यदि अस्माकं मनसि यत् तमः वर्तते, यदा तमः उत्कटं भवति तदानीं किं भवति इति चेत् तदानीम् अस्माभिः लोके इदं करणीयं वर्तते, इदं न करणीयम् इति कृत्याकृत्यविवेकप्रज्ञाया वर्तते। कृत्याकृत्यविवेकः इति वर्तते। इदं कृत्यम् इदं मया करणीयं लोके, इदं न करणीयम् इति अस्माकं ज्ञानं भवेत्। परन्तु तादृशज्ञानशून्यता तदेव विमूढम् इत्युच्यते। मनसि किं करणीयं किं न करणीयम् इति यदि ज्ञानं न भवति अस्माकं, यदि विवेकः यदि न उदेति तर्हि अस्माकं मनः मूढं विमूढम् इत्यर्थः। कृत्याकृत्यज्ञानशून्यम् आत्मनः स्वस्य मनः तदेव उक्तं रजस्तमोभ्याम् आक्षिप्तं विमूढं मन आत्मनः इति उक्तं। तत्र अन्वयः कथं भवति? रजसा आक्षिप्तं तमसा विमूढं भवति स्वस्य मनः आत्मनः मनः स्वस्य मनः तत्। अतः तादृशमनः यद्वर्तते धारणया तैलधारावत्
अव्युच्छिन्नया स्मृत्या यच्छेत् विषयेभ्यः आहृत्य मनः ध्येयमग्नं यथा भवति तथा कर्तव्यम् इति उच्यते। रजोगुणेन किं सम्पन्नम् अस्माकं? रजोगुणेन मनः अक्षिप्तम्, अर्थात् विषयपदार्थान् प्रति गच्छति मनः। अस्माभिः किं करणीयं? तादृशम् आत्मनः मनः, स्वस्य मनः यच्छेत्, यच्छेत् नाम निगृहेत्। कथं निग्रहः कथं भवति इति चेत् धारणया यच्छेत्। धारणया नाम तैलधारावत् अव्युच्छिन्नया स्मृत्या निरन्तर भगवत्स्मरणेन निरन्तरं भगवत्स्मरणं करणीयं भवति। यदा निरन्तरं भगवत्स्मरणं क्रियते तदानीं विषयेभ्यः सकाशात् मनः पुनः प्रत्यावृतं भवति, विषयपदार्थान् प्रति नैव गच्छति। कुतः न गच्छति? भगवत्स्मरणात्। यदा भगवत्स्मरणं श्रीकृष्णस्य स्मरणं क्रियते तदानीं श्रीकृष्णः एव यथा अस्माकं मनः अन्यत्र न गच्छेत् तथा व्यवस्थां स एव श्रीकृष्णः करोति। कदा करोति? यदा अस्माभिः श्रीकृष्णस्य वारं वारं भूयो भूयः पुनः पुनः निरन्तरं यदि स्मरणं क्रियते तदानीमेव सः तथा करोति। अतः धारणया मनः यच्छेत् इति उक्तम्। आहृत्य किं करणीयं? मनः यच्छेत् धारणया ध्येयमग्नं कुर्यात्। यत् ध्येयं वर्तते अस्माकं, ध्येयः कः? ध्येयः सदा सवितुमण्डलमध्यवर्ती इति उक्तं किल? तद्वदेव ध्येयः कः? श्रीकृष्णः। तत्र अस्माकं पुनः मनः निक्षिपेत्। या धारणा वर्तते तत्कृतं मलं रजस्तमोभ्याम् आप्तं राग अविद्यादिमलं हन्ति। या तत्कृतं मलं हन्ति, अर्थात् या धारणा तत्कृतं मलं हन्ति, रजोगुणेन तमोगुणेन मनसि यद्मलं समुत्पन्नं तन्मलं यत् हन्ति, या धारणा हन्ति किल, तया धारणया मनः यच्छेत्। मनसः निग्रहं करणीयम्। अर्थात् मनसः अन्येभ्यः विषयेभ्यः आहृत्य युक्तायुक्तविवेकचिन्तनं विधाय श्रीकृष्णे अस्माकं मनः यथा भवति तथा करणीयम् इति उच्यते। रजस्तमोभ्याम् आक्षिप्तं विमूढं मन आत्मनः यच्छेद्धारणया धीरः हन्ति या तत्कृतं मलं। या धारणा तत्कृतं मलं हन्ति तया धारणया मनः यच्छेत् इति अन्वयः। यच्छेत् यस्यां सन्धार्यमाणायां योगिनो भक्तिलक्षणः आशु सम्पद्यते योगः आश्रयं भद्रमीक्षतः इति उच्यते। तदपि उच्यते न केवलं रागादिमलनाशः धारणायाः फलं, या धारणा कृता अस्माभिः, अर्थात् तैलधारावत् अव्युच्छिन्नया स्मृत्या, अविच्छिन्ना या स्मृतिः वर्तते सा स्मृतिरेव धारणा इत्युच्यते। धारणायाः फलं किं? रागस्य तमसः मलनाशः इत्येतावन्न, किन्तु निरन्तरभक्तिलक्षणयोगश्च। निरन्तरम् अस्माकं मनसि भगवद्विषयकभक्तिं प्रवर्धयति, वर्धयते। कहाँ का वर्धयते? धारणा वर्धयते। धारणा नाम अविच्छिन्ना भगवत्स्मृतिः इति उक्तम्। एवञ्च निरन्तरभक्तिलक्षणयोगः तदानीं जाग्रतो भवति इति उच्यते। यस्यां सन्धार्यमाणायां
योगिनः तदेव उच्यते यस्यां धारणायां सन्धार्यमाणायां सर्वजगदेकाश्रयं भद्रं भगवन्तं ईक्षतः चिन्तयतः भगवन्तमेव ईक्षतः चिन्तयतः योगिनः योगिनः भक्तिलक्षणः योगः आशु संपद्यते योगिनः आशु संपद्यते अर्थात योगिभिः आशु शीघ्रमेव भक्तिलक्षणयोगः तैः सम्पादितो भवति कुतः भवति धारणया धारणायाः फलं किं यस्यां सन्धार्यमाणायां योगिनः यस्यां सन्धार्यमाणायां भक्तिलक्षणः योगः आशु तेषां सम्पद्यते इति उक्तम् तत्र भद्रमीक्षतः आश्रयं तस्य अर्थः कः इति चेत् तत्र धारणायां सत्यां सर्वजगदेकाश्रयं भद्रं भगवन्तं तत्र भद्रम् इत्यस्य किं भद्रम् इत्यस्य भद्रं कल्याणं भद्रं मङ्गलं शुभम् इति अमरकोशः भद्रं नाम मङ्गलं कल्याणम् इत्यर्थः मङ्गलानां मङ्गलं किं श्रीकृष्णः अतः अत्र भद्रं नाम भगवन्तम् इत्यर्थः एवञ्च भद्रम् ईक्षतः भगवन्तम् ईक्षतः ईक्षतः इत्यस्य दर्शनम् इति नार्थः चिन्तयतः इत्यर्थः साक्षात् भगवतः चिन्तनं यदि मनसा करोति चिन्तयतः योगिनः योगिनः अर्थात् योगी योगिनो योगिनः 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 इत्यस्य षष्ठी एकवचनं योगिनः भक्तिलक्षणयोगः आशु संपद्यते तेषां भक्तिलक्षणयोगः तेषाम् आशु शीघ्रमेव आगच्छति भदि कल्याणे इति धातुः अतः कल्याणं नाम मङ्गलम् इत्यर्थः अतः भद्रं नाम कल्याणम् इत्येव अर्थः मङ्गलं भगवान् विष्णुः मङ्गलं मधुसूदनः मङ्गलं देवकी पुत्रो मङ्गलं गरुडध्वजः इति उच्यते अस्माभिः श्लोकः अतः मङ्गलं नाम किं मङ्गलं भगवान् विष्णुः मङ्गलं नाम विष्णुः एव मङ्गलं मङ्गलानाञ्च मङ्गलं कः विष्णुः अतः अत्र भद्रमीक्षतः मङ्गलं विष्णुम् ईक्षतः चिन्तयतः योगिनः आशु शीघ्रमेव शीघ्रमेव तेषां योगः आशु संपद्यते इति उक्तम् यस्यां सन्धार्यमाणायां योगिनो भक्तिलक्षणः आशु संपद्यते योगः आश्रयं भद्रमीक्षतः राजोवाच एतत्सर्वं मनसि आकलय्य परीक्षित राजा वदति परीक्षित राजः इदानीं वदति यथा सन्धार्यते ब्रह्मन् धारणा यत्र सम्मता यादृशी वा हरेत् आशु पुरुषस्य मनोमलं तदेव इदानीं परीक्षित वदति विशेषबुभुत्सया विशेषं ज्ञातुं तस्य मनसि इदानीम् इच्छा समुत्पन्ना अतः राजा इदानीं तदधिकृत्य एव प्रश्नं करोति किं करोति यथा सन्धार्यते ब्रह्मन् धारणा यत्र सम्मता यादृशी वा हरेदाशु पुरुषस्य मनोमलम् इदानीं सः इदानीं पृच्छति यथा यत्र यादृशी यथा इत्यस्य यदा यत्र यादृशी इति यत्शब्दाः अत्र सर्वे प्रश्नार्थाः अत्र यत्शब्दस्य यत्र यत्शब्दप्रयोगः क्रियते तत्र तत्शब्दः तत्शब्दस्य अध्याहारः क्रियते एवं किल एवञ्च कुत्र इति शब्दः कुत्र इति शब्दः यद्यपि कुत्र इति शब्दः प्रश्नार्थवाचकः इति भाति परन्तु भागवते श्रीमदाचार्यैः उच्यते
यत्र इति शब्दोऽपि क्वचित् प्रदेशे प्रश्नार्थको भवति। अतः यत्र, अत्र, यथा, यत्र, यादृशी इति शब्दाः अत्र प्रयुक्ताः वर्तन्ते। तेषां ते शब्दाः प्रश्नार्थकाः शब्दाः। यतश्चोदेति सूर्यः इति वर्तते। यतश्चोदेति सूर्यः इत्यत्र अर्थः कः? सूर्यः यत्र उदेति इति प्रश्नः। तत्र यतः इति यच्छब्दस्य प्रश्नार्थकत्वं प्रसिद्धम्। यतश्चोदेति सूर्यः यच्छब्दस्तु परामर्शे प्रश्नार्थे चापि बण्यते इति श्रुतिरपि वर्तते, अभिधानश्रुत्यभिधानमपि वर्तते। अतः यच्छब्दस्य परामर्शे वर्तते। यः रामः वनं गतः स एव रामः कानने वालिं निहतवान् इति परामर्शरूपार्थे यच्छब्दस्य प्रयोगः तत्र तत्र क्रियते, तत्सर्वत्र दृश्यते। परन्तु यच्छब्दस्य परामर्शे तथैव प्रश्नार्थेऽपि चापि बण्यते इति उक्तम्। एवञ्च प्रश्नार्थे च यच्छब्दस्य प्रयोगः क्वचित् अस्माकम् उपलभ्यते। कुत्र उपलभ्यते? यतश्चोदेति सूर्यः इति प्रश्नः। सूर्यः कुत्र उदेति इत्येव प्रश्नः। एतस्मिन् प्रश्नार्थे यतः इति शब्दप्रयुक्तः। अतः अत्रापि यथा, यत्र, यादृशी इति एते शब्दाः प्रश्नार्थवाचकाः इति ज्ञातव्यम्। एवं तथा च यथा इत्यस्य अर्थः कः? यथा नाम कथम् इत्यर्थः। यत्र इत्यस्य अर्थः कः? कुत्र इति अर्थः। यादृशी इत्यस्य अर्थः कः? कीदृशी इत्यर्थः अर्थः। एवञ्च अत्र यथा संधार्यते ब्रह्मन् धारणा यत्र सम्मता यादृशी वा हरेदाशु पुरुषस्य मनोमलम् इत्यत्र यथा इत्यस्य कथम्, हे ब्रह्मन्, हे पूजनीय गुरो, यथा संधार्यते इति उक्तम्। यथा संधार्यते इत्यस्य कथं संधार्यते मनः इत्यर्थः। यत्र इत्यस्य कुत्र इत्यर्थः। यादृशी इत्यस्य कीदृशी इत्यर्थः। एवञ्च तादृश अर्थं स्वीकृत्य अत्र वक्तव्यं। कथं ब्रह्मन् सम्मता धारणा कथं संधार्यते, तस्य धारणायाः संधारणं कथम् इति प्रश्नः। यत्र इयं धारणा संधार्यते इति प्रश्नः। यादृशी धारणा अस्माकं पुरुषस्य मनः मनोमलं शीघ्रमेव हरेत् इति कीदृशी इति तत्र प्रश्नः कृतः। कीदृशी धारणा इति अर्थः अत्र। एवञ्च प्रश्नत्रयाणाम् अत्र अवकाशः उपलब्धः। एवञ्च प्रश्नत्रयस्यापि इदानीं शुकाचार्यः उत्तरं वदति। श्रीशुक उवाच, यथा संधार्यते इत्यस्य किमर्थः? कथं धारणा संधार्यते इति प्रश्नः कृतः। तस्य इदानीम् उत्तरं दीयते। जितासनो जितश्वासो जितसङ्गो जितेन्द्रियः स्थूले भगवतो रूपे मनः संधारयेद्धिया। इदानीं वेदान्तविचाराः सर्वे इदानीं भागवते सुष्ठु निरूपिताः। उपनिषदि यद्यदुक्तं वर्तते तत्सर्वं संगृह्य अत्र उच्यते। अतः अर्थोऽयं ब्रह्मसूत्राणां भारतार्थविनिर्णयः गायत्री भाष्यरूपोऽसु वेदार्थपरिबृंहितः पुराणानां साररूपः ग्रन्थो 18,000 श्रीमद्भागवताविदः इत्येतत् सर्वम् आरम्भे एव उक्तं किल, तदत्र अस्माभिः ज्ञातव्यम्। अतः शुकाचार्यः परीक्षित् राजम् उद्दिश्य धारणा नाम का
कुत्र धारणा भवति, कथं धारणा अस्माभिः सम्पादनीया इत्यस्य सर्वस्यापि इदानीम् उत्तरं वक्तुम् आरब्धवान्। हरये नमः। हरे हरये नमः। ज्ञातं वा? आं समीचीनं। समीचीनं। अतः एतत् सर्वं वेदान्तविचाराः वेदान्त समीचीनतया अवगन्तव्यः। हम्म, एवं सर्वम् उच्यते इदानीम्। अतः धारणा नाम किम्, एतत् सर्वम् उच्यते। हम्म, सुन्दरम्। अतीव सुन्दरम्। अस्तु।